तृतीयः सर्गः। श्रुत्वा वस्तु समग्रं तद्धर्मात्मा धर्मसंहितं व्यक्तमन्वेषते भूयो यद्वृत्तं तस्य धीमतः। उपस्पृश्योदकं सम्यक् मुनिस्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणावेक्षते गतिं। रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण स राष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः। हसितं भाषितं चैव गतिर्या यच्च चेष्टितं तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति। स्त्रीतृतीयेन च तथा यत्प्राप्तं चरता वने सत्यसन्धेन रामेण तत्सर्वं चान्ववैक्षता। ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः। पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण समाद्युतिः अभिरामस्य रामस्य चरितं कर्तुमुद्यतः। कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरं स यथा कथितं पूर्वं नारदेन महर्षिणा रघुवंशस्य चरितं चकार भगवान् ऋषिः। जन्म रामस्य सुमहद्वीर्यं सर्वानुकूलतां लोकस्य प्रियतां शान्तिं सौम्यतां सत्यशीलतां नानाचित्रकथाश्चान्या विश्वामित्रसमागमे जानक्याश्च विवाहं च धनुषश्च विभेदनम्। राम राम विवादं च गुणान् दाशरथेस्तथा तथा रामाभिषेकं च कैकेय्या दुष्टभावतां विधातं चाभिषेकस्य रामस्य च विवासनं राज्ञः शोकविलापं च परलोकस्य चाश्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनं निषादाधिपसंवादं सूतोपावर्तनं तथा। गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियां पादुकाग्र्याभिषेकं च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागतम् अनुसूया सहास्यां च अङ्गरागस्य चार्पणं दर्शनं चाप्यगस्त्यस्य धनुषो ग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं करत्रिशिरसोरुत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं शबरीदर्शनं चैव हनुमद्दर्शनं तथा विलापं चैव पम्पायां राघवस्य महात्मनः ऋष्यमूकस्य गमनं सुग्रीवेण समागमं प्रत्ययोत्पादनं सख्यं बाली सुग्रीव विग्रहं बाली प्रमथनं चैव सुग्रीव प्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनं कोपं राघवसिंहस्य बलानाम् उपसंग्रहं दिशप्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनं प्रायोपवेशनं चापि सम्पातेश्चैव दर्शनं पर्वतारोहणं चैव सागरस्य च लङ्घनं समुद्रवचनाच्चैव मैनाकस्यापि दर्शनं राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्याथ विचिन्तनं
आपानभूमिगमनम् अवरोधस्य दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानां सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च सीतायाश्चाभिभाषणम् राक्षसी तर्जनं चैव त्रिजटा स्वप्नदर्शनं मणिप्रदानं सीताया वृक्षभङ्गं तथैव च राक्षसी विद्रवं चैव किङ्कराणां निबर्हणं ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं प्रतिप्लवनमेवाथ मधूनां हरणं तथा राघवाश्वासनं चैव मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनं विभीषणेन संसर्गं वधूपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीतावाप्तिमरेः पुरे विभीषणाभिषेकं च पुष्पकस्य निवेदनम् अयोध्यायाश्च गमनं भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराज्यरञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चित् रामस्य वसुधातले यच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः अनागतं च यत्किञ्चित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे काव्यसंक्षेपो नाम तृतीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।